कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानीं सहितं नमामि। कर्पूरपूरेण मनोहरेण सुवर्णपात्रं दरसंस्थितेन प्रदीपभाषा सहसा गतेन नीराञ्जनं ते भुवि दर्शयामि। निराञ्जनस्तु माङ्गल्यं कर्पूरेण समन्वितं चन्द्रार्कवह्निसंयुक्तं आरत्रीं प्रतिगृह्यताम्। आरात्रिकं समर्पयामि।